इंद्राणां चेतः कमलवन बालातपरुचे भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिचे प्रेयस्यात् तरुणधर शृङ्गारलहरी कबीराभिर्वाग्भिर्विदति सतां रञ्जनममी सवित्रीभिर्वाचा शशिमणिशिलाभङ्ग रुचिर्वचिन्यात्याभिस्त्वां सहजननि संचिन्तयति यः सकर्ता काव्यानां भवति महतां पङ्किरुचिभिर्वचोभिर्वाग्देवी वदनकमलामोद मधुरैः तनुज्जायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीं अरुणिमणिमग्नां स्मरति यः भवत्यस्य त्रस्यत् वनहरिण शालीननयना सगोर्वश्यावश्य कति कति न गीर्वाण गणिका मुखं बिन्दुं कृत्वा कुशयुगमतस्तस्य तततो हरार्थं ध्यायेत्यो हरमहिषिते मन्मदकलां ससत्य संक्षोभं नयति वनिता इद्यति लको त्रिलोकीमभ्यासो भ्रमयति रवीन्द्र स्तनयुगा किरन्ति मग्गेभ्यः किरणानि कुरुम्बामृतरसं गृहीत्वा मादत्ते हिमकर शिलामूर्तिमिव यः ससर्पाणां दर्पं समयति सकुदाधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधार शिरया